नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। ऐक्यराष्ट्रसभा मध्ये पाकिस्तानं विरुध्य प्रत्याघातं कृत्वा भारतं जम्मू कश्मीर परामर्शादयः अपलपनीय वस्तुतयः भवन्ति। अधिनिवेश प्रदेशांशान् त्वरितरीत्या परित्यक्त्वा अग्रे गन्तव्यमिति पाकिस्तानाय चेतावनीं दत्त्वा भारतम् हमास आतंकवाद जनेभ्यः कोഴിക്കോട് देशे विशेष प्रार्थना आचरणं जातमस्ति। कार्यक्रमे अस्मिन् लीग जनाः विविध मुस्लिम संस्था जनाः च भागं गृहीतवन्तः। मारित हमास नेत्रे यहिया सिन्वराय विशेष प्रार्थना प्रवृत्ता घटनायां प्रतिषेधमपि शक्तियुक्तं भवति। भाजपा नेतृजनान् द्रष्टुं राजीव चन्द्रशेखरः राज्यसमितिः समित्यङ्गान् च संघाटयिष्यन्ति। नूतनदायित्ववाहकान् ख्यापयिष्यति। मोर्चा विभागेभ्यः अपि नूतन नेतृत्वं भविष्यति इति सूचना। वार्ताः विस्तरेण। भाजपा नेतृजनान् द्रष्टुं राजीव चन्द्रशेखरः राज्यसमितिः समित्यङ्गान् च संघाटयिष्यन्ति। नूतनदायित्ववाहकान् ख्यापयिष्यति। युवमोर्चा विभागेभ्यः अपि नूतन नेतृत्वं भविष्यति इति सूचना। एतत् सम्बन्धी वार्तांशान् प्रति। दायित्ववाहनात् परं सम्मर्दमान चर्चा विषये व्यापृतः भवति भाजपा राज्याध्यक्षः तथा तस्य संस्था नेतृत्वं च। नूतनाध्यक्षस्य दायित्ववाहनात् परं केरलराज्यसमितिं तथा 40-शताङ्गसंस्था समितेः समायोजनापि भविष्यन्ति। इतः परं युवमोर्चया साकं विविध संस्था विभागेभ्यः नूतन दायित्ववाहकान् आयोजनीयमस्ति। भाजपा राष्ट्रीय नेतृत्वस्य अनुमतेः पश्चात् नूतन दायित्ववाहकजनानां व्यापनमपि एतदनु भविष्यति। ये योग्याः सन्ति तेषां कृते गणनां दत्त्वा एव पुनः संघाटनम्। जानपदीय दायित्ववाहकान् कालविलम्बतां विना घोषयन्ति। राज्याध्यक्षदायित्ववाहनात् पश्चात् प्रमुखजनैः साकं मेलनं निश्चितमस्ति राजीव चन्द्रशेखरस्य। समाजे विद्यमान विविध धार्मिक नेतृजनैः साकं तथा सामाजिक नेतृजनैः साकं च एतदनु चर्चां भविष्यति। समये एव नूतन राज्याध्यक्षाय हृद्य स्वागतसत्कारं प्रचलति दलमेलनेषु। वार्तादलं जनम्। जम्मू कश्मीरस्थ कत्वा स्थाने आतङ्कजनेभ्यः कृते परिशोधनां प्रचलन्ति। प्रदेशे आतङ्कवादयः सन्ति इति गुप्तवाणीं प्राप्य मार्च 23 दिनाङ्कात् परं सुरक्षासेनाङ्गैः साकं तथा रक्षिपुरुषविभागाः अपि परिशोधनां कुर्वन्तः सन्ति। समयेव गतदिने प्रवर्तसङ्घटनस्थानात् आयुधवस्तूनि भक्ष्यवस्तूनि च प्राप्तानि सन्ति। ऐक्यराष्ट्रसभा मध्ये पाकिस्तानं विरुध्य प्रत्याघातं कृत्वा भारतं जम्मू कश्मीर परामर्शादयः अपलपनीय वस्तुतयः भवन्ति। अधिनिवेश प्रदेशांशान् त्वरितरीत्या परित्यक्त्वा अग्रे गन्तव्यमिति पाकिस्तानाय चेतावनीं दत्त्वा भारतं। वार्तांशान् प्रति। कश्मीर विषये पाकिस्तानः ऐक्यराष्ट्रसभा समितौ अनुवर्तमानरीत्या क्रियमाणप्रस्तावस्य पश्चादेव इयं सूचना। कश्मीर भारतस्य अविभाज्य भूप्रदेशं भवति। पाकिस्तानस्य अनुचितं परामर्शादयः परित्यक्तव्यमिति च भारतप्रतिनिधिः पर्वतनेनी हरीश व्यक्तयति स्म। जम्मूकश्मीरस्य एकं भागं पाकिस्तानः अनधिकृतरीत्या अधीनतायां वहितमस्ति। भूप्रदेशं त्यक्त्वा गन्तव्यमस्ति इति पर्वतनेनी हरीश अवदत्। India is compelled to note that the delegate of Pakistan has yet again resorted to unwarranted remarks on the Indian Union territory of Jammu and Kashmir. Such repeated references neither validate their illegal claims nor justify their state-sponsored cross-border terrorism. Jammu and Kashmir was, is, and will always be an integral part of India. Pakistan continues to illegally occupy the territory of Jammu and Kashmir, which it must vacate. We would advise Pakistan not to try to divert the attention of this forum to drive their parochial and divisive agenda. भारतस्य परमाधिकारे प्रश्नकरणं कदापि न अङ्गीकरिष्यति इति सः ऐक्यराष्ट्रसभायां व्यक्तीकरोत्। कश्मीरस्थ भूप्रदेशेषु सीमारेखान् उल्लङ्घ्य आतङ्कवादं पाकिस्तान करोति इति हरीश आरोपयति स्म। पाक अधिनिवेश जम्मू कश्मीर भारतस्य अविभाज्य भागं भवति। त्वरितरीत्या एव भूप्रदेशान् भारतस्य भागं कारयिष्यन्ति इति प्रतिरोधमन्त्री राजनाथ सिंहः अपि अवदत्। वार्तादलं जनम्।
हमास आतङ्कवादजनेभ्यः कोळिकोडदेशे विशेषप्रार्थनाचरणं जातमस्ति। कार्यक्रमे अस्मिन् लीग् जनाः विविध मुस्लिं संस्थाजनाः च भागं गृहीतवन्तः। मारित हमास नेत्रे यहिया सिन्वराय विशेषप्रार्थनाप्रवृत्ता घटनायां प्रतिषेधमपि शक्तियुक्तं भवति। नकारात्मकरीत्या विश्वशान्तिमुल्लङ्घ्य कार्यकरणं कुर्वन्ति हिंसात्मककार्यम् आचरन्ति तादृशान् जनान् एव नेतृपरिवेशं ददाति कोഴിക്കോടस्थ सोलिडारिटी मूवमेंट समितिः। न केवलमेतत् पालस्तीन् मध्ये हमास पक्षस्य कार्यकरणं स्वतन्त्रप्राप्त्यर्थं क्रियमाणम् आचरणं भवति। एते रक्तसाक्षिजनाः सन्ति इत्यपि सोलिडारिटी मूवमेंट अधिकृताः वादयन्ति। किन्तु स्वतन्त्रता निमित्तं भारते कदापि एतादृशजनानां प्रतिषेधाचरणं न सञ्जातमस्ति। पुनः कथम् एते स्वतन्त्रसेनाङ्गाः भवन्ति, एतेषां शान्तिध्वंसनं कथं स्वतन्त्रता निमित्तं प्रतिषेधं भवन्ति इति प्रश्नकरणं कुर्वन्ति सामान्यजनाः। वार्तादलं जनम्। ऋणसमर्पणे तथा तत्र प्रवर्तमान कालविलम्बतायां जप्ति न भविष्यति इति उदीरितमान मुख्यमन्त्रिणः प्राक्सूचनायां स्पष्टरहितरीत्या वाचमुक्त्वा नियमसभायां मन्त्री VN वासवन्। मुख्यमन्त्रिणः ख्यापनात् परमपि केरळे इतरवित्तकोशाः व्यापकरीत्या जप्तिनिर्देशग्रहणे अग्रे गच्छन्ति। काले अस्मिन् भवति मन्त्री VN वासवस्य स्पष्टरहितवाणी। ഇപ്പോൾ ഈ കാര്യത്തിൽ ഗവൺമെൻറ് പ്രഖ്യാപിച്ച നയത്തിന് വ്യത്യസ്തമായി നടക്കുന്ന സർഫാസി ആക്ട് ആപ്ലിക്കബിൾ ആയിട്ടുള്ള ഇപ്പോൾ ബാങ്കിംഗ് റെഗുലേഷൻ ആക്ടിൻ്റെ പരിധിയിൽ വരുന്ന കേരള ബാങ്കും അതുപോലെ തന്നെ അർബൻ ബാങ്കുകളുമാണ് പ്രാഥമിക സംഘത്തിൽ ഗവൺമെൻറ് പ്രഖ്യാപിച്ച നയങ്ങൾക്ക് വിധേയമായിട്ടാണ് പോകുന്നത്. नागपुर प्रतिषेधाचरणस्य मुख्यसूत्रधारस्य फाहिम खानस्य गृहं नाशितमस्ति। अट्टकद्वये विद्यमान निवासरचना एव नाशितवन्तः। ये आतङ्कवादं विघटनवादं सर्वं लक्ष्यं वहन्ति तेभ्यः उचितं प्रत्युत्तरं ददाति इति मुख्यमन्त्री फडणवीस इत्यस्य प्राक्सूचनायाः पश्चात् भवति प्रक्रमोऽयम्। विकसित भारतमिति ख्यापना प्रधानमन्त्रिणः नरेन्द्रमोदिनः मुख्यराजनैतिकलक्ष्ये एकः भवति इति राज्यपालः राजेन्द्र विश्वनाथ अर्लेकर्जी। राजनैतिककार्यम् उचितमेव, किन्तु उपयुक्तस्थाने उचितरीत्या तस्य प्रयोगं कार्येत् तर्हि युवजनानां दायित्वं भवति विषयेऽस्मिन् अग्रे गमनमपि इति अर्लेकर्जी व्यक्तयति स्म। कार्यवट्टं साई लक्ष्मीबाई नेशनल कॉलेज मध्ये भाषमाणः आसीत् अयम्। If we talk of politics today, politics has become a very bad word, isn't it? We know politics, okay, I am away from this. Why so? Because the politicians have made this. Politicians have made this very particular field very spoiled one. But that has to be changed. Politics is not a bad field. Politics is a good field. But you have to have good intentions within yourself. वार्ता संस्कृतमत्र संवदिते। अग्रिमवार्ता संस्कृतं श्वः सायं पादोन 5 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दर्शयतां। शुभं भूयात्।